मित्राणि नमस्कारः। नवमी कक्षायाः मणिका संस्कृत अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं सप्तमाभ्यासस्य 6. भागं पठामः। अस्मिन् भागे वयं मिश्रिताभ्यासं पठामः। मित्राणि, अधोलिखितानां वाक्यानां वर्तमानकालतः भूतकाले परिवर्तनं कुर्मः। प्रथमं वाक्यं वर्तते शिष्यः गुरुं नमति इति। अस्मिन् वाक्ये क्रियापदं किमस्ति? अस्मिन् वाक्ये क्रियापदं नमति इति अस्ति। नमति इति क्रियापदे नम् धातुः अस्ति। नम् धातोः भूतकालस्य रूपाणि एवं भवन्ति: अनमत्, अनमताम्, अनमन्, अनमः, अनमतम्, अनमता, अनमम्, अनमाव, अनमाम इति। अधुना वर्तमानकालवाक्यस्य भूतकाले परिवर्तनं कुर्मः। नमति इति क्रियापदस्य स्थाने भूतकालस्य प्रथमपुरुषस्य एकवचनस्य क्रियापदं यदि लिखामः तर्हि वाक्यं भूतकाले परिवर्तितं भवति। नमति इति क्रियापदं वर्तमानकालस्य प्रथमपुरुषस्य एकवचनस्य अस्ति। अस्य परिवर्तनमपि भूतकालस्य प्रथमपुरुषस्य एकवचने एव भवति। भूतकाले अस्य रूपं वर्तते अनमत् इति। अतः भूतकाले वाक्यं भवति शिष्यः गुरुम् अनमत् इति। एवमेव अन्येषु वाक्येषु अपि परिवर्तनं कुर्मः। अग्रिमं वाक्यं वर्तते त्वं कार्यं करोषि इति। अस्मिन् वाक्ये क्रियापदं किम्? अस्मिन् वाक्ये क्रियापदम् अस्ति करोषि इति। करोषि इति क्रियापदं कृ धातोः लट्लकारमध्यमपुरुषस्य एकवचनस्य वर्तते। कृ धातोः भूतकालस्य रूपाणि एवं भवन्ति: अकरोत्, अकुरुताम्, अकुर्वन्, अकरोः, अकुरुतम्, अकुरुता, अकरवम्, अकुर्व, अकुर्म इति। अधुना वाक्यस्य परिवर्तनं कुर्मः। करोषि इति क्रियापदस्य स्थाने लङ्लकारस्य किं क्रियापदं भवति? करोषि इति क्रियापदस्य स्थाने लङ्लकारस्य क्रियापदं भवति अकरोः इति। अतः भूतकाले वाक्यं भवति त्वं कार्यम् अकरोः इति। तृतीयं वाक्यं वर्तते शिक्षकः असत्यवादिने छात्राय क्रुध्यति इति। क्रुध्यति इति क्रियापदं क्रुद्ध धातोः लट्लकारस्य प्रथमपुरुषस्य एकवचनस्य अस्ति। क्रुद्ध धातोः भूतकालस्य रूपाणि एवं भवन्ति: अक्रुध्यत्, अक्रुध्यताम्, अक्रुध्यन्, अक्रुध्यः, अक्रुध्यतम्, अक्रुध्यत, अक्रुध्यम्, अक्रुध्याव, अक्रुध्याम इति। क्रुध्यति इति क्रियापदस्य स्थाने भूतकाले किं क्रियापदं भवति? क्रुध्यति इति क्रियापदस्य स्थाने भूतकाले क्रियापदं भवति अक्रुध्यत् इति। अतः भूतकाले वाक्यं भवति शिक्षकः असत्यवादिने छात्राय अक्रुध्यत् इति। अग्रिमं वाक्यं वर्तते बालाः नीतिशास्त्रं शृण्वन्ति इति। अस्मिन् क्रियापदं किम्? अस्मिन् वाक्ये क्रियापदम् अस्ति शृण्वन्ति इति। शृण्वन्ति इति क्रियापदं श्रु धातोः लट्लकारस्य प्रथमपुरुषस्य
बहुवचनस्य रूपं वर्तते। शुरुधातोः भूतकालस्य रूपाणि एवं भवन्ति: अशृणोत्, अशृणुताम्, अशृण्वन्, अशृणोः, अशृणुतम्, अशृणुत, अशृणवम्, अशृणव, अशृणुम इति। अधुना वाक्यस्य परिवर्तनं कुर्मः। भूतकालस्य प्रथमपुरुषस्य बहुवचने किं रूपम् अस्ति? भूतकालस्य प्रथमपुरुषस्य बहुवचने अशृण्वन् इति रूपम् अस्ति। अतः अस्य वाक्यस्य भूतकाले परिवर्तनं भवति: बालाः नीतिशास्त्रम् अशृण्वन् इति। अन्तिमं वाक्यम् अस्ति: पितरौ स्नेहेन पुत्रस्य अङ्गानि स्पृशतः इति। अस्मिन् वाक्ये क्रियापदं किम्? अस्मिन् वाक्ये क्रियापदं वर्तते स्पृशतः इति। स्पृशतः इति क्रियापदं स्पृश् धातोः लट्लकारस्य प्रथमपुरुषस्य द्विवचनस्य रूपम् अस्ति। स्पृश् धातोः भूतकालस्य रूपाणि एवं भवन्ति: अस्पृशत्, अस्पृशताम्, अस्पृशन्, अस्पृशः, अस्पृशतम्, अस्पृशत, अस्पृशम्, अस्पृशाव, अस्पृशाम इति। अधुना वाक्यपरिवर्तनं कुर्मः। स्पृशतः इति क्रियापदस्य भूतकाले किं रूपं भवति? स्पृशतः इति क्रियापदस्य भूतकाले रूपं भवति अस्पृशताम् इति। अतः भूतकाले वाक्यपरिवर्तनं भवति: पितरौ स्नेहेन पुत्रस्य अङ्गानि अस्पृशताम् इति। अधोलिखितानां वाक्यानां भूतकालतः वर्तमानकाले परिवर्तनं कुर्मः। प्रथमं वाक्यं वर्तते: योऽयं स्वकार्यम् अकुरुत इति। अस्मिन् वाक्ये क्रियापदं किम्? अस्मिन् वाक्ये क्रियापदं वर्तते अकुरुत इति। अकुरुत इति क्रियापदं कृधातोः लङ्लकारस्य मध्यमपुरुषस्य बहुवचनस्य रूपम् अस्ति। कृधातोः लट्लकारस्य क्रियापदानि पश्यामः: करोति, कुरुतः, कुर्वन्ति, करोषि, कुरुथः, कुरुथ, करोमि, कुर्वः, कुर्मः इति। अकुरुत इति क्रियापदस्य स्थाने लट्लकारस्य मध्यमपुरुषस्य बहुवचनस्य क्रियापदं यदि लिखामः तर्हि वाक्यं वर्तमानकाले परिवर्तनं भवति। लट्लकारस्य मध्यमपुरुषस्य बहुवचने किं रूपम् अस्ति? लट्लकारस्य मध्यमपुरुषस्य बहुवचने कुरुथ इति रूपम् अस्ति। अतः वर्तमानकाले वाक्यं भवति यूयं स्वकार्यं कुरुथ इति। एवमेव अन्येषां वाक्यानाम् अपि परिवर्तनं कुर्मः। द्वितीयं वाक्यं वर्तते वयं कलमेन सुन्दरं लेखम् अलिखाम इति। अलिखाम इति लिख् धातोः लङ्लकारस्य उत्तमपुरुषस्य बहुवचनस्य रूपम् अस्ति। लिख् धातोः लट्लकारस्य रूपाणि एवं भवन्ति: लिखति, लिखतः, लिखन्ति, लिखसि, लिखथः, लिखथ, लिखामि, लिखावः, लिखामः इति। अलिखाम इति क्रियापदस्य स्थाने लट्लकारस्य उत्तमपुरुषस्य बहुवचनस्य क्रियापदं यदि लिखामः तर्हि वाक्यं वर्तमानकाले परिवर्तितं भवति। लिख् धातोः लट्लकारस्य उत्तमपुरुषस्य बहुवचने किं रूपं भवति? लिख् धातोः लट्लकारस्य उत्तमपुरुषस्य बहुवचने लिखामः इति रूपं भवति। अतः वर्तमानकाले
वाक्यं भवति वयं कलमेन सुन्दरं लेखं लिखामः इति। तृतीयं वाक्यं वर्तते आवां नित्यं पाठम् अस्मराव इति। अस्मराव इति क्रियापदं स्मृ धातोः उत्तमपुरुषस्य द्विवचनस्य रूपम् अस्ति। स्मृ धातोः लट्लकारस्य रूपाणि एवं भवन्ति स्मरति, स्मरतः, स्मरन्ति, स्मरसि, स्मरथः, स्मरथा, स्मरामि, स्मरावः, स्मरामः इति। अस्मराव इति क्रियापदस्य स्थाने लट्लकारस्य उत्तमपुरुषस्य द्विवचनस्य क्रियापदं यदि लिखामः तर्हि वाक्यं वर्तमानकाले परिवर्तितं भवति। स्मृ धातोः लट्लकारस्य उत्तमपुरुषस्य द्विवचने किं रूपं भवति? स्मृ धातोः लट्लकारस्य उत्तमपुरुषस्य द्विवचने स्मरावः इति रूपं भवति। अतः वर्तमानकाले वाक्यं भवति आवां नित्यं पाठं स्मरावः इति। चतुर्थं वाक्यं वर्तते अहं मात्रा सह मातुलगृहम् अगच्छम् इति। अस्मिन् वाक्ये क्रियापदं वर्तते अगच्छम् इति। अगच्छम् इति क्रियापदं गम् धातोः लङ्लकारस्य उत्तमपुरुषस्य एकवचनस्य अस्ति। गम् धातोः लट्लकारस्य रूपाणि एवं भवन्ति गच्छति, गच्छतः, गच्छन्ति, गच्छसि, गच्छथः, गच्छथा, गच्छामि, गच्छावः, गच्छामः इति। अगच्छम् इति क्रियापदस्य लट्लकारे किं रूपं भवति? अगच्छम् इति क्रियापदस्य लट्लकारे रूपं भवति गच्छामि इति। अतः वाक्यस्य वर्तमानकाले वाक्यं भवति अहं मात्रा सह मातुलगृहं गच्छामि इति। अन्तिमं वाक्यं वर्तते शिष्यः गुरुं प्रश्नान् अपृच्छत् इति। अस्मिन् वाक्ये क्रियापदं किम्? अस्मिन् वाक्ये क्रियापदं वर्तते अपृच्छत् इति। अपृच्छत् इति क्रियापदं पृच्छ धातोः अस्ति। पृच्छ धातोः लट्लकारस्य रूपाणि एवं भवन्ति पृच्छति, पृच्छतः, पृच्छन्ति, पृच्छसि, पृच्छथः, पृच्छथा, पृच्छामि, पृच्छावः, पृच्छामः इति। वाक्यस्य वर्तमानकाले परिवर्तनं कर्तव्यं किल? पृच्छ धातोः लट्लकारस्य प्रथमपुरुषस्य एकवचनस्य किं रूपं भवति? पृच्छ धातोः लट्लकारस्य प्रथमपुरुषस्य एकवचनस्य रूपं भवति पृच्छति इति। अतः वाक्यस्य वर्तमानकाले वाक्यं भवति शिष्यः गुरुं प्रश्नान् पृच्छति इति। अधुना भूतकालः इत्यस्मिन् अभ्यासे अस्माभिः यत् अधीतं तत् एकवारं स्मरामः। अनद्यतने लङ्। अनद्यतने भूते अर्थे वर्तमानात् धातोः लङ्लकारः भवति। यथा रामः ह्यः विद्यालयम् अगच्छत्। तदनन्तर वयं पठितवन्तः यत् लङ्लकारे पदनिर्माणे अ योज्यते यथा अपठत् इति। ततः परम् अस्माभिः अधीतं यत् उपसर्गात् पूर्वम् अकारः योजनीयः यथा उप अविशत् अर्थात् उपाविशत्। तदनन्तरम् अस्माभिः ज्ञातं यत् लङ्लकारे अपि द्वे पदे भवतः एकं भवति परस्मैपदं, द्वितीयं भवति आत्मनेपदं। यथा परस्मैपदे अपठत् इति, आत्मनेपदे अयाचत इति। लङ्लकारे प्रत्येकं पदे नवरूपाणि भवन्ति यथा पृच्छति, पृच्छतः,
पृच्छन्ति, पृच्छसि, पृच्छथः, पृच्छथ, पृच्छामि, पृच्छावः, पृच्छामः इति। मित्राणि, अनेन सह सप्तमाभ्यासस्य षष्ठः भागः समाप्तः भवति। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।